श्री वाराही स्तुति। कृष्णवर्णां तु वाराही महिषस्तां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्राभयान् वामे सूकरास्यं भजाम्यहम्। नमोऽस्तु देवि वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जय क्रोडास्तु वाराही देवी त्वां च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाहोस्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः। चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनि ते नमो नमः। जगस्तम्भिनि वन्दे त्वां जिह्वस्तम्भनकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योग्ने वाचात्मिके नमः। टचतुष्टयरूपे त्वां शरणं सर्वदा भजे। उमात्मिके फट्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विदानुवदर्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्।